श्रीमद्भागवत महापुराणं दशमोऽध्यायम्। शौनक उवाच हत्वा स्वरिक्थस्पृद आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजैः प्रत्यवरुद्धभोजनः कथं प्रवृत्तः किमकारशीत्ततः। सूत उवाच वंशं कुरोर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्यईश्वरो युधिष्ठिरं प्रीतमना बभूवः। निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्तविज्ञानविधूतविभ्रमः शशासगामिन्द्र इवाजिताश्रयः परिध्युपान्तामनुजानुवर्तितः। कामं ववर्षपर्जन्यः सर्वकामदुघामही सिशिचुः स्म व्रजान् गावः पयसोधस्वतीर्मुदा। नद्यः समुद्रा गिरयः सवनस्पतिवीरुधः फलन्त्योषधयः सर्वाः कामं मन्वृतु तस्य वै। नाधयो व्याधय क्लेशा दैवभूतात्महेतवः अजातशत्रावभवन् जन्तूनां राज्ञि कर्हिचित्। उषित्वा हास्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय वसुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिष्वज्याभिवाद्यतम्। आरुरोह रथं कैश्चित् परिष्वक्तोऽभिवादितः। सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः न सेहिरे विमुह्यन्तो विरहं शार्ङ्गधन्वनः। सत्सङ्गान्मुक्तदुःसङ्गो हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनम्। तस्मिन्यस्तधियः पार्थाः सहेरन् विरहं कथं दर्शनस्पर्शसंलाप शयनासनभोजनैः सर्वे ते निमिषैरक्षैः तमनुद्धृतचेतसः वीक्षन्तस्नेहसम्बद्धा विचेलुस्तत्र तत्रः न्यरुन्धन्नुद्गलद्बाष्पम् औत्कण्ठ्याद्देवकीसुते निर्यात्यगारान्नो भद्रम् इति स्याद् बान्धवस्त्रियः मृदङ्गशङ्खभेर्यश्च वीणापणवगोमुखाः धुन्धुर्यानकघण्टाद्या नेदुर्दुन्दुभयस्तथा प्रासादशिखरारूढाः कुरुनार्योदिदृक्षया ववृषुः कुसुमैः कृष्णं प्रेमव्रीडास्मितेक्षणाः। सितातपत्रं जग्राह मुक्तादामविभूषितं रत्नदण्डं गुडाकेशः प्रियः प्रियतमस्यः। उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमैरेजे मधुपतिः पथि। अश्रूयन्ताशिषः सत्याः तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः। अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसां कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः। स वै किलायं पुरुषः पुरातनो य एक आसीद विशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्निशि सुप्तशक्तिषु। स एव भूयो निजवीर्यचोदितां स्वजीवमायां प्रकृतिं सिसृक्षतीम् अनामरूपात्मनि रूपनामनि विधित्समानोऽनुससार शास्त्रकृत्। स वा अयं यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमातरिष्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेषसत्त्वं परिमाष्टुमर्हति। स वा अयं सख्यनुगीतसत्कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया
सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमोधियो नृपा जीवन्ति तत्रैष हि सत्त्वतः किल धत्ते भगं सत्यमृतं दयाम्यशो भवाय रूपाणि दधत्युगे युगे अहो अलं श्लाघ्यतमं यदोः कुलम् अहो अलं पुण्यतमं मधोर्वनं यदेष पुंसां वृषभः श्रियः पतिः स्वजन्मना चङ्क्रमणेन चाञ्चति अहो बत स्वर्यशसस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेशितं स्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं व्रतस्नानहुतादिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति याः सख्यधरामृतं मुहुः व्रजस्त्रियः सम्मुमुहुर्यदाशयाः या वीर्यशुल्केन हृता स्वयंवरे प्रमथ्य चैद्यप्रमुखान् हि शुष्मिनः प्रद्युम्न साम्बाम्बसुतादयोपरा याश्चाहृता भौमवधे सहस्रशः एताः परं स्त्रीत्वमपास्तपेशलं निरस्तशौचं बत साधु कुर्वते यासां गृहात् पुष्करलोचनः पतिः न जात्वपैत्याहृतिभिर्हृदि स्पृशन् एवं विधा गदन्तीनां स गिरः पुरयोषितां निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः पृतनां गोपीथाय मधुद्विषः परेभ्यः शङ्कितस्नेहात् प्रायुङ्क्तचतुरङ्गिणीम् अथ दूरागतान् शौरिः कौरवान् विरहातुरान् संनिबध्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधन्वमतिक्रम्य सौवीराभीरयोः परान् आनर्तान् भार्गवोपागाच्छ्रान्तवाहो मनाग्विभुः तत्र तत्रत्यैः हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चात् गविष्ठो गां गतस्तदा ओं तत्सत् इति श्रीमद्भागवते महापुराणे प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकागमनं नाम 10मोऽध्यायः।